ॐ श्री परमात्मने नमः। अथ दशमोऽध्यायः विभूतियोगः। श्रीभगवानुवाच भूय एव महाबाहो शृणु मे परं वचः। यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितमाम्यया। न मे विद्युसुरगणाः प्रभवं न महर्षयः। अहमादिर्हि देवानां महर्षीणां च सर्वशः। यो मामजमनादिं च वेत्ति लोकमहेश्वरम्। असम्मूढसमृत्येषु सर्वपापैः प्रमुच्यते। बुद्धिर्ज्ञानमसम्मोहः क्षमा सत्यं दमः शमः। सुखं दुःखं भवो भावः भयं चाभयमेव च। अहिंसा समता तुष्टिः तपोदानं यशो यशः। भवन्ति भावा भूतानां मत्त एव पृथग्विधाः। महर्षयः सप्त पूर्वे चत्वारो मनवस्तथा मद्भावा मानसा जाताः। येषां लोक इमः प्रजाः एतां विभूतिं योगं च मम यो वेत्ति तत्त्वतः। सोऽविकम्पेन योगेन युज्यते नात्र संशयः। अहं सर्वस्य प्रभवः मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधा भावसमन्विताः। मच्चित्ता मद्गतः प्राणाः बोधयन्तः परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च। तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते। तेषामेवानुकम्पार्थम् अहमज्ञानमजं तमः नाशयाम्यात्मभावस्थः ज्ञानदीपेन भास्वता। अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यम् आदिदेवमजं विभुम्। आहुस्त्वां ऋषयः सर्वे देवर्षिर्नारदस्तथा असितो देवलो व्यासः स्वयं चैव ब्रवीषि मे। सर्वमेतद्रुतं मन्ये यन्मां वदसि केशव। न हि ते भगवन् व्यक्तिं विदुर्द्वेषानदानवाः। स्वयमेवात्मनात्मानं वेत्त्यत्वं पुरुषोत्तम। भूतभावन् भूतेश देवदेव जगत्पते। वक्तुमर्हस्तशेषेण दिव्या ह्यात्मविभूतयः। याभिर्विभूतिभिर्लोकान् इमां सत्त्वं व्यवाप्य तिष्ठसि। कथं विद्यामहं योगिन् त्वां सदा परिचिन्तयन्। केषु केषु च भावेषु चिन्त्योऽसि भगवन्मया। विस्तरेणात्मनो योगां विभूतिं च जनार्दन। भूयः कथयः तृप्तिः शृण्वतो नास्ति मोऽमृतम्। श्रीभगवानुवाच इन्तते कथयिष्यामि दिव्या ह्यात्मविभूतयः। प्राधान्यतः कुरु श्रेष्ठ नास्यन्तो विस्तरस्य मे। अहमात्मा
लोकेश सर्वभूताशयस्थितः अहमादिश्च मध्यं च भूतानामन्त एव च आदित्यानामहं विष्णुः ज्योतिषां रविसञ्जयान् मरीचिर्मरुतामस्मि नक्षत्राणामहं शशी वेदानां सामवेदोऽस्मि देवानामस्मि वासवः इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना रुद्राणां शङ्करश्चास्मि वित्तेषो रक्ष रक्षसां वसूनां पावकश्चास्मि मेरुशिखरामहं पुरोदशां च मुख्यं मां विद्धि पार्थः बृहस्पतिं सेनानीनामहं स्कन्दः सरसामस्मि सागरः महर्षीणां भृगुराहं गिरामस्तोकमक्षरं यज्ञानां जपयज्ञोऽस्मि स्थावराणां हिमालयः अश्वत्थसर्ववृक्षाणां देवर्षीणां च नारदः गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः उच्चैश्रवसमास्मानं विद्धि माममृतोद्भवम् ऐरावतं गजेन्द्राणां नराणां च नराधिपम् आयुधानामहं वज्रं धेनूनामस्मि कामधुक् प्रजनश्चास्मि कन्दर्पः सर्पाणामस्मि वासुकिः अनन्तश्चास्मि नागानां वरुणो यादसामहं पितॄणामर्यमा चास्मि यमः संयमतामहं प्रह्लादश्चास्मि दैत्यानां कालकलयतामहं मृगाणां च मृगोन्द्रोऽहं वैनतेजश्च पश्चिनाम् पवनः पवतस्मास्मि रामः शस्त्रभृतामहं जषाणां मकरश्चास्मि श्रोतसामस्मि जाह्नवी सर्गाणामन्तिरन्तश्च मध्यं चैवाहमर्जुन अध्यात्मविद्या विद्यानां वादप्रदवनातामहम् अक्षराणामकरोऽस्मि द्वन्द्वसामासिकस्य च अहमेवाक्षयः कालः दाताहं विश्वतोमुखः मृत्युसर्वहरश्चाहम् उद्भवश्च भविष्यताम् कीर्तिश्रीस्वाकनारीणां स्मृतिर्मेधा धृतिक्षमा बृहत्साम तथा साम्नां गायत्री छन्दसामहं मासानां मार्गशीर्षेऽहं ऋतूनां कुसुमाकरः च्यूतं चलयतामस्मि तेजस्तेजस्विनामहं ज्योऽस्मि व्यवस्योऽस्मि सत्त्वं सत्त्ववतामहम् वृष्णीनां वासवेवेऽस्मि पाण्डवानां धनञ्जयः मुनीनामत्यहं व्यासः कवीनामुषाना कविः दण्डो दमयतामस्मि नीतिरस्मि जिगीषतां मौनं चैवास्मि गुहानां ज्ञानसागरः
प्रवक्तामहम्। यच्चापि सर्वभूतानां बीजं तदहमर्जुन। न तदस्ति विना सत्स्यात् मया भूतं चराचरम्। नान्तोऽस्ति मम दिव्यानां विभूतीनां परन्तप। एष तूद्रेशतः प्रोक्तः विभूतेर्विस्तरो मया। यद्याद्विभूतिमत्सत्त्वं श्रीमद्योर्जितमेव वा तत्तदेवावगच्छत्वं मम तेजोशसम्भवम्। अथवा बहुनैतेन किं ज्ञातेन तवार्जुन। विष्टभ्याहमरिहिं कृष्णम् एकाशेन स्थितो जगत्। ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विभूतियोगो नाम 10मोऽध्यायः।